ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुष्य पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेद सिन्धुन्न नावादुरिताति परसि अग्ने अत्रिवन्मनसा गुणानोऽस्माकं भोज्यविता तनूनां पृतनाचितगुं सहमानमुग्रमग्निगुं हुवेम परमा सदत्सात् स नः परचतति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोऽसि कमिड्यो अध्वरेषु सनाच्च होता नव्यथसत्सि स्वां चाग्ने तनुवं प्रिप्रयस्वासोभ्यं च सौभगमाय जस्व गोभिरजुष्टमयुजोऽसिक्तं तवेन्द्रविष्णुरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्।